ॐ अस्मद्गुरुभ्यो नमः श्रीमते रामानुजाय नमः पितामहस्यापि पितामहाय प्राचेतसादेशफलप्रदाय श्रीभाष्यकारोत्तमदेशिकाय श्रीशैलपूर्णाय नमो नमस्तात् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरतवत्राद्याः पारिषड्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे अभङ्गुरकलादानस्थूलक्षत्वमीयुषे तुङ्गाय महसे तस्मै तुरङ्गायमुखेर्नमः कूयन्तं राम रामेची मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिगोकिलं वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं कोनयाति गतिं यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमगल्मषं गोष्पदीकृतवारासिं मसकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे नीलात्मजम् అంజనానందనం వీరం జానకీ శోకనాశనం కపీసమక్షాంధారం వందేలంకా భయంకరం ఆమిషీకృతమత్ గోష్పదీకృతసాగరం తృణీకృతదశగ్రీవం ఆంజనేయం సమాహ్యహం मनोजवं मारुततुल्यवेगं जितिन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानर्यूधमुख्यं श्रीरामदूतं तिरसान्नमामि उल्लङ्घ्य सिन्धो सलिलं सलीलं यस्योकवल्निं जनकात्मज्ञयाः आदाय तेनैव ददाहलङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि मारुतिं नमत राक्षसान्तकं वेदवेद्ये परे पुंसि जातेदशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना चरितं रघुनाथस्य कोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापादकनाशनम् శృంగన్ రామాయణం భక్ పాదం పదమే వా సతి బ్రహ్మణస్థానం బ్రహ్మణ పూజ్యే సల్మీకిరిసంభూత రామసాగరగామి పునాతిభువ్యామాయణమహానదీ శ్లోకసార సమాకీర్ణం సర్గకల్లోసంకూలం काण्डग्राहमहमीनं वन्दे रामायणार्णवम् यः कन्नाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकिर्वदनारविन्दगणितम् रामायणाख्यं मधु जन्मव्याधिजराविपत्तिमरणैः अत्यन्तसोपद्रवम् संसारं सविहाय गच्छति विष्णोः पदं शाश्वतं तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसस्यवधं निशामयध्वं श्रीराघवन्दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददणाय दाक्षं रामं निशाशरविनाशकरं नमामि वैदेहीसहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रवञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं परिवृतं रामं भजे श्यामलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीव राघवेणा पालिता दासोहम कौसलेन्द्र सेम से क्लिष्टकर्मण हनुमान शत्रुसैयाहंतामज नावण सहस्रम मे युद्धे प्रतिबल भवे शिलाभस्तु प्रहरत पादपैश सहस्रशा अर्धयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां धर्मात्मा सत्यसन्धश्च रामोदासरधीर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जहिरावणिं तपःस्वाध्यायनिरतं तपस्वि वाग्विदां वरम् नारदं परिपप्रच्छा वाल्मीकिर्मुनिपुङ्गवं श्रीरघुनन्दनपरब्रह्मणे नमः श्रीसीतारामचन्द्रपरब्रह्मणे नमः ॐ अस्मद्गुरुभ्यो नमः